श्रीमद्भागवत महापुराणं पञ्चमस्कन्धः अथ चतुर्थोऽध्यायः। ஐந்தாவது ஸ்கந்தம் நான்காவது அத்தியாயம். ரிஷபதேவரின் ஆட்சி. ஸ்ரீசுக உவாச்ச அத்தः தமுத்பத்யைவ அபிவ்யஜ்யமான பகவன் லக்ஷணம் साम्योपशमवैराग्य ऐश्वर्यमहा विभूतिभिः अनुदिनमेदमानानुभावं प्रकृतयः प्रजा ब्राह्मणाः देवताश्च अवनितलसमवनाय अतितरां जगृतुः तस्य हवा इत्थं वर्ष्मणा वरीयसा बृहच्छ्लोकेन सौजसा बलेन श्रिया यशसा वीर्यशौर्याभ्यां च पिता ऋषभैतीदं नाम चकार तस्य हीन्द्रः स्पर्धमानः भगवान् वर्षे नववर्ष तदवधार्य भगवान् ऋषभदेवः योगेश्वरः प्रहस्य आत्मयोगमायया स्ववर्षम् अजनाभं नाम अभ्यवर्षत् नाभिस्तु यथाभिलषितं सुप्रजस्त्वम् अवरुध्याति प्रमोदभरविह्वलो गद्गदाक्षरया गिरा स्वैरं गृहीत नरलोकसधर्मं भगवन्तं पुराणपुरुषं मायाविलसितम् अतिर्वत्सतातेति सानुरागम् उपलालयन् परां निर्वृतिम् उपगतः विदितानुरागमापौरप्रकृतिजनपदः राजा नाभिः आत्मजं समयसेदुरक्षायाम् अभिषिच्य ब्राह्मणेषु उपनिधाय सह मेरुदेव्या विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवमुपासीनः कालेन तन्महिमानम् अवाप यस्य पाण्डवेयश्लोकौ उदाहरन्ति को नु तत्कर्म राजर्षे नाभेरन्वाचरेत् पुमान् अपत्यताम् अगात्यस्य हरिः शुद्धेन कर्मणा ब्रह्मण्योऽन्यः कुतो नाभेः विप्रा मङ्गलपूजिताः यस्य बर्हिषि यज्ञेशं दर्शयामासुरोजसा अतः भगवान् ऋषभदेवः स्ववर्षं कर्मक्षेत्रम् अनुमन्यमानः प्रदर्शितगुरुकुलवासः लब्धवरैः गुरुभिः अनुज्ञातः गृहमेदीनां धर्मान् अनुशिक्षमानः जयन्त्याम् इन्द्रदत्तायाम् उभयलक्षणं कर्म समाम्नायां नातम् अभियुञ्जन् आत्मजानाम् आत्मसमानानां शतं जनयामास येषां खलु महायोगी भरतः ज्येष्ठः श्रेष्ठगुण आसीत् येनेदं वर्षं भारतमिति व्यपदिशन्ति तमनुकुशावर्तः इलावर्तः ब्रह्मावर्तः मलयः केतुर्भद्रसेन इन्द्रस्पृग्विदर्भः कीकट इति नवनवतिप्रधानाः कविर्हरिः अन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोत द्रुमिलश्चमसः करभाजनः इति भागवत धर्मदर्शनाः
नवभागवताः तेषां सुचरितं भगवन्महिमोपबृंहितं वसुदेवनारदसंवादम् उपशमायनम् उपरिष्टाद्वर्णयिष्यामः यवीयांस एकाशीतिर्जायन्ते याः पितुरादेशकराः महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मविशुद्धाः ब्राह्मणा बभूवुः। भगवान् ऋषभसंज्ञः आत्मतन्त्रः स्वयं नित्यनिवृत्तान् अर्थपरम्परः केवलानन्दानुभव ईश्वर एव विपरीतवत्कर्माणि आरभमानः कालेनानुगतं धर्म्यम् आचरणेन उपशिक्षयन् अदद्वितां सम उपशान्तः मैत्रः कारुणिको धर्मार्थयशः प्रजानन्दामृतावरोधेन गृहेषु लोकं नियमयत्। यद्यच्छीर्षण्याचरितं तत्तद् अनुवर्तते लोकः यद्यपि स्वविदितं सकलधर्मं ब्राह्मं गुह्यं ब्राह्मणै दर्शितमार्गेण समाधिभिः उपायैर्जनताम् अनुशशास द्रव्यदेशकालवयः श्रद्धद्विक् विविधोत्तेषोपचितैः सर्वैरपि क्रतुभिः यथोपदेशं शतकृत्वयियाज्य भगवदर्षभेन परिरक्ष्यमानः एतस्मिन् वर्षेण कश्चन पुरुषः वाञ्छति अविद्यमानम् इव आत्मनः अन्यस्मात् कथञ्चन किमपि कर्हिचित् अपेक्षते भर्तर्यनुसवनं विजृम्भितस्नेहातिशयम् अन्तरेण स कदाचित् अठमानः भगवान् ऋषभः ब्रह्मावर्तकतः ब्रह्मर्षि प्रवरसभायां प्रजानां निशामयन्तीनाम् आत्मजान् अवहितात्मनः प्रश्रय प्रणयबर सुयन्त्रिदानपि उपशिक्षयन् इति होवाच। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमस्कन्धे चतुर्थोऽध्यायः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।